योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः यतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन च अद्य पुनरेकवारम् अस्माभिः परमपावनेऽस्मिन् भाद्रपदमासे शुक्लपक्षे पूर्णिमायां भृगुवासरे एतदनुसारं सेप्टेम्बर् मासस्य तत्र 29तमे दिनाङ्के 23 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवद्विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं वयं मङ्गलाचरणपूर्वकं स्वजीवनं मङ्गलं कर्तुं यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। जीवब्रह्मणोः ऐक्यम् इत्यस्मिन् सन्दर्भे काचित् चर्चा चलति। अत्र अस्माभिः ज्ञातं यदिदं सकलं विश्वं नानारूपं प्रतीतमज्ञानात् तत्सर्वं ब्रह्मैव प्रत्यस्ताशेषभावना दोषम्। यत् इदं सकलं विश्वं नानारूपं प्रतीतं तत्प्रतीतम् अज्ञानात् प्रतीतम्। विविधप्रकारेण एतस्य जगतः यः परिचयः भवति तद् अज्ञानात् भवति, नान्यथा तत्सर्वं ब्रह्म एव, अन्यत् किमपि नास्ति। अत्र भावदोषं विचाराणां काचित् मर्यादा अस्ति इति कृत्वा अस्माभिः पृथक्तया अवलोक्यते इति अस्माभिः ज्ञातम्। भ्रान्तिः अस्ति इति कृत्वा जगति विद्यमानाः विविधाः पदार्थाः विविधैः नामभिः वयं जानीमः। ततः अग्रे भगवत्पादाः कथयन्ति मृत्कार्यभूतोऽपि मृदो न भिन्नः कुम्भोऽस्ति सर्वत्र तु मृत्स्वरूपात् न कुम्भरूपं पृथगस्ति कुम्भः कुतो मृषा कल्पितनाममात्रः। मृत्कार्यभूतः अपि मृदः न भिन्नः कुम्भः अस्ति सर्वत्र तु मृत्स्वरूपात् न कुम्भरूपं पृथक् अस्ति कुम्भः कुतः मृषा कल्पितनाममात्रः इति पदच्छेदः अस्ति। तर्हि अत्र एकम् उदाहरणं दत्तं वर्तते। मृदा विनिर्मितः घटः, तर्हि कुम्भः, एतस्य कुम्भस्य अत्र उदाहरणं दत्तमस्ति। कुम्भः निर्मितः अस्ति मृत्तिकया, मृदः विनिर्मितः कुम्भः अस्ति, किन्तु कुम्भः मृत्तिकायाः विकारः एव अस्ति। मृत्तिकया
वा मृत्तिकायाः एव विकारः अयं कुम्भः वर्तते। अतः अयं कुम्भः मृत्तिकायाः भिन्नः नास्ति। मृत्तिकया मृदा एव विनिर्मितः अस्ति, किन्तु स्वरूपदृष्ट्या अस्माभिः तत्र घटः इति संज्ञा दीयते, कुम्भः इति संज्ञा दीयते। अयं कुम्भः अस्ति। नान्यथा वास्तविक रूपेण तात्विक दृष्ट्या यदि अवलोक्यते चेत् सः कुम्भः नास्ति, सा मृत्तिका अस्ति। मृत्तिकया एव निर्मितः कुम्भः अस्ति। अतः अस्माभिः तत्त्वं वक्तव्यं भवति। वयं तत्त्वं न वदामः। मृत्तिकया यस्य घटस्य निर्माणं जातं, यस्य कुम्भस्य निर्माणं जातम् इति कृत्वा वयं कुम्भः इति संज्ञां वदामः। तद्वत् यदि मानवाः गच्छन्ति तर्हि अयं जनः गच्छति, अयं जनः गच्छति इति अस्माभिः न वक्तव्यं भवति। प्रायः अस्माभिः वक्तव्यं भवति पञ्चमहाभूतैः निर्मितं शरीरं गच्छति, किन्तु वयं वदामः अनेन नाम्ना प्रसिद्धः अयं जनः गच्छति, एतस्य जनस्य इदं नाम अस्ति, अयं गच्छति, इयं गच्छति इति वयं वदामः। किन्तु तात्विकदृष्ट्या अवलोक्यते चेत् किं वक्तव्यं भवति? स्थूल शरीरं गच्छति, सूक्ष्म शरीरं गच्छति, कारण शरीरं कारणमस्ति इति कृत्वा स्थूल शरीरं सूक्ष्म शरीरं गच्छति, पञ्चमहाभूतैः निर्मितमिदं शरीरं गच्छति, तर्हि सत्कर्मजन्यं साधनं गच्छति। एवं प्रकारेण तत्र तात्विकदृष्ट्या वक्तव्यं भवति। किन्तु अस्माकं व्यवहारं जगत् भिन्नमस्ति इति कृत्वा वयं तथा वदामः। मृत्तिकया निर्मितः कुम्भः अस्ति, अतः कुम्भः अस्ति इति न मृत्तिका एव अस्ति वा मृत्तिकया निर्मितः अयं कुम्भः अस्ति इति अस्माभिः वक्तव्यं भवति। किन्तु वयं मृत्तिकां विस्मरामः। घटः इति संज्ञा प्रदत्ता, कुम्भः इति संज्ञा प्रदत्ता इति कृत्वा तेन नाम्ना एव वयं व्यवहारं कुर्मः। किन्तु अयं कुम्भः मृत्तिकया भिन्नः नास्ति, किन्तु तस्य कुम्भस्य अस्माभिः नाम संज्ञा कृता वर्तते। नाम संज्ञा, नामपदं प्रयुक्तं, तत्र संज्ञा कृता अस्ति। नान्यथा मृत्तिकया एव निर्मितः कुम्भः अस्ति। तद्वत् तात्विकदृष्ट्या यदि अस्माभिः अवलोक्यते चेत् मृत्तिका एव अस्ति। कुम्भः अस्ति, किन्तु कुम्भेऽपि मृत्तिका अस्ति वा मृत्तिकया कुम्भः रचितः वर्तते। एकः कुम्भः अस्ति यस्मिन् कुम्भे गङ्गाजलं पूरितमस्ति। एकः कुम्भः तादृशः अस्ति यत्र दुग्धं पूरितमस्ति। एकः कुम्भः तादृशः अस्ति यत्र मधु पूरितमस्ति। एकः कुम्भः तादृशः अस्ति यत्र पञ्चामृतम् अस्ति। एकः कुम्भः तादृशः अस्ति यत्र केवलं जलम् अस्ति। गङ्गाजलं भिन्नं, केवलं सामान्यं जलं भिन्नं। तर्हि एवं प्रकारेण विविधैः पदार्थैः पूरिताः एते सर्वेपि कुम्भाः सन्ति। किन्तु वयं किं वदामः? गङ्गाजलेन पूरितः कुम्भः, दुग्धेन पूरितः कुम्भः, मधुना पूरितः कुम्भः, पञ्चामृतेन पूरितः कुम्भः, जलेन पूर्णः कुम्भः। एवं प्रकारेण वयम् उपयोगं कुर्मः, व्यवहारं कुर्मः। अतः नामानि भिन्नानि भिन्नानि भवन्ति, किन्तु अन्ततो गत्वा अस्माभिः भवतु येन केन पदार्थेन पूरितः कुम्भः अस्ति, पृष्ठे तु कुम्भशब्दः आगच्छति, किन्तु तत्र कुम्भेऽपि मृत्तिका एव अस्ति इति अस्माभिः मृत्तिकायाः विकारः कुम्भः अस्ति इति वयं पूर्णं न वदामः। पूर्णं न वदामः इति कृत्वा पूर्णं ज्ञानमपि न भवति। पूर्णं ज्ञानं न भवति पश्चात् यद् व्यावहारिकं ज्ञानम् अस्ति तद् व्यावहारिकं ज्ञानमेव सत्यं ज्ञानम् अस्ति इति अस्माभिः प्रतीयते। तथा नास्ति इति कृत्वा तादृशं वक्तव्यं भवति येन अनुसन्धानं भवेत्। अस्माभिः जगति ये केचन पदार्थाः विलोकिताः, वयं यत्किमपि पश्यामः भवतु तस्य नामपदं भिन्नं भिन्नम् अस्ति, किन्तु एतत् सर्वं ब्रह्म एव अस्ति इति विचिन्त्य अस्माभिः व्यवहारः कर्तव्यः भवति। वयं तद् न कुर्मः। अतः अत्र भगवत्पादाः कथयन्ति मृत्कार्यभूतः अपि मृदः न भिन्नः। मृत्तिकायाः भिन्नः कुम्भः नास्ति, कुम्भात् भिन्ना मृत्तिका नास्ति। सुवर्णात् भिन्नम् आभूषणं नास्ति, आभूषणात् भिन्नं सुवर्णम् अस्ति। यदि आभूषणं नास्ति चेदपि सुवर्णं तु अस्ति, किन्तु यदि सुवर्णं नास्ति चेत् आभूषणम् अपि नास्ति। तद्वत् मृत्तिका अस्ति इति कृत्वा कुम्भः अस्ति,
कुंभः अस्ति इति कृत्वा मृत्तिका अस्ति इति न, परमात्मा अस्ति इति कृत्वा जीवात्मा अस्ति, जीवात्मा अस्ति इति कृत्वा परमात्मा अस्ति इति न। एवं प्रकारेण अत्र उदाहरणमिदं प्रदत्तं वर्तते यत् कस्य उदाहरणं चलति एतत् सर्वं तत्सर्वं ब्रह्मैव, तत्सर्वं ब्रह्मैव इत्यस्य विस्तारः वर्तते अत्र। कुम्भोऽस्ति सर्वत्र तु मृत्स्वरूपात्, सर्वत्र यावन्तः कुम्भाः सन्ति, भूतले पृथिव्यां यावन्तः कुम्भाः सन्ति ते सर्वेपि कुम्भाः मृत्स्वरूपात् कुम्भाः सन्ति। तत्र मृत्तिका अस्ति तस्मात् कारणात् ते कुम्भाः सन्ति इति कृत्वा कुम्भाः सन्ति इति न, अपि तु मृत्तिका एव वर्तते इति अस्माभिः वक्तव्यं भवति, व्यवहारः कर्तव्यः भवति, वयं न वदामः। तर्हि न कुम्भरूपं पृथगस्ति कुम्भः, कुतो मृषा कल्पित नाम मात्रः। नाम मात्रेण अस्माभिः संज्ञा भिन्ना कृता वर्तते, किन्तु तात्विक दृष्ट्या तु एकमेव तत्र समानं कार्यमस्ति, समानं स्वरूपं वर्तते। भवतु यस्य कस्यापि पदार्थस्य तत्र पूर्णमस्ति, तेन पदार्थेन पूरितः कुम्भः अस्ति, किन्तु पृष्ठे तु कुम्भशब्द एव आगच्छति। गंगाजलेन पूरितः कुम्भः, दुग्धेन पूरितः कुम्भः, मधुना पूरितः कुम्भः, तर्हि सर्वत्र कुम्भः अस्ति। तद्वत् कुम्भस्यापि पृष्ठे मृत्तिका तु आगच्छति एव, किन्तु तां मृत्तिकां वयं न स्मरामः, तां मृत्तिकां वयं न वदामः, तस्य उल्लेखं न कुर्मः, तस्य पदार्थस्य उल्लेखं न कुर्मः इति कृत्वा वास्तविकं ज्ञानं यदस्ति तस्मात् अस्माकं पृथक्ता भवति, वयं पृथक् भवामः। अतः तादृशं न भवेत् इति कृत्वा अस्माभिः एतस्मिन् ब्रह्माण्डे, एतस्मिन् जगति यत्किमपि अस्माभिः अवलोक्यते दृश्यते तत्सर्वं ब्रह्मस्वरूपमस्ति। पंच अथर्वशीर्षाणि सन्ति, तत्र अस्माभिः गणपत्यथर्वशीर्षे उच्यते त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो सर्वं त्वमेवासि। तर्हि गणपतेः वन्दना क्रियते चेत् सर्वत्र गणपति ब्रह्मरूपेण, विष्णुरूपेण, शिवरूपेण, सूर्यरूपेण, चन्द्ररूपेण, अग्निरूपेण तस्य माहात्म्यं दर्शितमस्ति। तद्वत् शिव अथर्वशीर्षं पश्यामः चेत् तत्र सर्वं शिवतत्त्वमेव अस्ति, सर्वं शिवे एव प्रतिष्ठितमस्ति इति वयं तत्र पाठे वदामः। तद्वदत्र ब्रह्माण्डे यत्किमपि अवलोक्यते तर्हि तस्य पृष्ठे ब्रह्म एव एकं तत्त्वं कारणभूतमस्ति इति अस्माभिः वक्तव्यं भवति, स्मर्तव्यं भवति। अस्माकं स्मृतौ तद् न भवति। केन कारणेन न भवति? व्यवहारकारणेन न भवति। कारणम् अस्माकं व्यवहारे एव तादृशाः शब्दाः न सन्ति। नान्यथा अस्माभिः यत्किमपि अवलोक्यते, ग्रन्थः अवलोक्यते, यदि अस्माकं हस्ते पुस्तकमस्ति तर्हि इदं पुस्तकमस्ति, किन्तु इदं पुस्तकमपि ब्रह्मस्वरूपमस्ति। तद्वयं न वदामः इदं पुस्तकमस्ति, इदं यन्त्रमस्ति, इदं भवनमस्ति, इदं पात्रमस्ति। एवं प्रकारेण विविधाः पदार्थाः सन्ति, तेषां पदार्थानां वयं केवलं नाम्ना उपयोगं कुर्मः, किन्तु तत्र सर्वत्र ब्रह्मतत्त्वम् अस्ति। तद्वयं न वदामः, अस्माकं व्यवहारे नास्ति इति कृत्वा तादृशी तात्विकी दृष्टि अपि सहजतया अस्माकं व्यवहारे नागच्छति। अन्यथा यदि बालः बाल्यावस्थायां भवति तर्हि तस्यां बाल्यावस्थायामपि यदि तस्य बालकस्य माता एवं च तस्य पिता आबाल्यात् एव तथा व्यवहारं कुर्वन्ति, यदि व्यवहारं कुर्वन्ति, बालकः पृच्छति इदं किम् अस्ति? बाल्यावस्थायां बहवः प्रश्नाः भवन्ति। बालकः पृच्छति इदं किम्, इदं किम्, इदं किम् इति पृच्छति, किन्तु तस्मिन् समये वयं परिचयं कारयामः। इदं ध्वनियन्त्रमस्ति, इदं पुस्तकमस्ति, इदं गृहमस्ति, इयं पादुका अस्ति, एवं प्रकारेण। किन्तु अस्माभिः तेन समम् एव अत्रापि ब्रह्मतत्त्वमस्ति, अत्रापि ब्रह्मतत्त्वमस्ति, अत्रापि ब्रह्मतत्त्वमस्ति, एवं प्रकारेण तत्र बोधः देयः भवति चेत् सः बालः यदा वृद्धिं गच्छति क्रमेण तस्य दृष्टौ अपि एतद् ब्रह्मतत्त्वं स्थिरं भवति, किन्तु वयं तद् न कुर्मः इति कृत्वा अस्माकं या तात्विकी दृष्टिः अस्ति सा दृष्टिः स्थगिता भवति। तत्र
अयं दृष्टिकोणः यः आवश्यकः अस्ति तस्य आवश्यकस्य दृष्टिकोणस्य तत्र विकासः न भवति। नाम्ना एव व्यवहारं कुर्मः। अयं अनेन नाम्ना प्रसिद्धः अस्ति, अयं मातुलः अस्ति, अयं पितृभ्यः अस्ति, इयं माता अस्ति, इयं पिता अस्ति, किन्तु वयं तथा न वदामः एतेषु सर्वेषु ब्रह्मतत्त्वमस्ति, अत्रापि ब्रह्मतत्त्वमस्ति, अत्रापि ब्रह्मतत्त्वमस्ति इति वयं न वदामः। मृत्तिकायाः घटः अस्ति, जलनिपूरितः घटः अस्ति, एवं प्रकारेण व्यवहारं कुर्मः। तेन कारणेन किं भवति, यद् वास्तविकं ज्ञानमस्ति तद् बहु दूरं गच्छति, एवं च व्यावहारिकं ज्ञानमेव अस्माकं जीवने तिष्ठति। पारमार्थिकं ज्ञानं यद् आवश्यकमस्ति तस्य पारमार्थिकस्य ज्ञानस्य विकासः विस्तृतिः न भवति। अतः अत्र उक्तम् एतत् जगत् परिवर्तनशीलं वर्तते, अतः अस्माभिः एतन्न विस्मर्तव्यं। तस्य परिवर्तनशीलस्य जगतः वयं परिचयं कारयामः, किन्तु परिवर्तनशीले जगति अपि यद् अपरिवर्तनशीलं तत्त्वमस्ति तत् तत्त्वं वयं न स्मरामः। यत्र परिवर्तनं नागच्छति, यत्र विकारः नागच्छति तस्य उल्लेखं न कुर्मः। मृत्तिका अस्ति, मृत्तिकायाः विकारः कुम्भः अस्ति, तर्हि कुम्भे अस्माकं व्यवहारः अस्ति, मृत्तिकया सह अस्माकं सम्बन्धः नास्ति, मृत्तिकायाः उल्लेखः नास्ति, अस्माकं व्यवहारे मृत्तिका शब्दः नास्ति। यदि मृत्तिकायाः घटः कुम्भः अस्ति चेत् तद्वदत्र उक्तम् एतस्य परिवर्तनशीलस्य जगतः स्मरणम् अस्माभिः क्रियते, किन्तु तद् विस्मर्तव्यम् इति पारमार्थिकं ज्ञानं कथयति। इदं पारमार्थिकं ज्ञानं किं कथयति, परिवर्तनशीलस्य जगतः विस्मरणं भवतु, किन्तु परिवर्तनशीले जगति यद् अपरिवर्तनशीलं तत्त्वमस्ति ब्रह्मतत्त्वं तत् तत्त्वं स्मरन्तु, एतद् ज्ञानमस्ति। अत्र भगवत्पादाः तत् कथयन्ति यद् ब्रह्मतत्त्वम् अपरिवर्तनशीलं वर्तते। सत्युगे यद् ब्रह्मतत्त्वम् आसीत् तदेव ब्रह्मतत्त्वं त्रेतायुगे आसीत्, तदेव द्वापरयुगे आसीत्, तदेव कलियुगे अस्ति, किन्तु जगति परिवर्तनं जातम्। त्रेतायुगे अयोध्या कालः आसीत्, तस्मिन् समये यादृशाः जनाः, यादृशी संस्कृतिः, यादृशः व्यवहारः, यादृशानि भवनानि आसन् तदस्माभिः न स्मर्यन्ते। कारणं तस्मिन् समये सर्वं पृथक् पृथक् आसीत्, एतस्मिन् समये सर्वं भिन्नं भिन्नम् अस्ति। भवतु समुद्रः तस्मिन् समये अपि तादृशः आसीत् यादृशः इदानीम् अस्ति, पर्वतः तस्मिन् समये अपि तादृशः, किन्तु पक्षौ समुद्रः सपक्षः आसीत्, पक्षेण सहितः आसीत्, सपक्षः आसीत्। वर्तमानकाले स्थिराः पर्वताः सन्ति, किन्तु पर्वतस्य स्वरूपं तस्मिन् समये यादृशम् आसीत् तादृशमेव अस्मिन् समये वर्तते। नद्यः तादृश्यः आसन् यादृश्यः इदानीं सन्ति, किन्तु परिवर्तनशीले संसारे अपरिवर्तनशीलं तत्त्वम् एकं ब्रह्मतत्त्वम् अस्ति, अन्यत् सर्वं परिवर्तनशीलं वर्तते। अतः नाम्ना आकारेण रूपेण सर्वं भिन्नं भिन्नं प्रतीयते, किन्तु तात्विकदृष्ट्या सर्वं समानम् एकमेव अस्ति इति अत्र भगवत्पादाः निरूपयन्ति। अतः मृत्तिकया निर्मितः घटः, मृत्तिकया निर्मितः कुम्भः यथा अस्माभिः संज्ञा दीयते, नामोच्चारणं क्रियते, व्यवहारं कुर्मः, किन्तु तत्त्वं न स्मरामः, तद्वत् अस्माकं शरीरेऽपि पंच ज्ञानेन्द्रियाणि सन्ति, पंच कर्मेन्द्रियाणि सन्ति, पंच तन्मात्राणि सन्ति, मनः अस्ति, बुद्धिः अस्ति, पंच प्राणाः सन्ति। पृथक् पृथक्तया अस्माभिः एतेषां सर्वेषाम् उल्लेखः क्रियते, किन्तु तात्विकदृष्ट्या तु एतस्मिन् शरीरेऽपि एकं ब्रह्मतत्त्वम् अस्ति, येन ब्रह्मतत्त्वेन इदं शरीरमस्ति, अनेन शरीरेण ब्रह्मतत्त्वमस्ति इति न। अतः अत्र इदम् अस्माभिः अवधेयं वर्तते, यदस्माकं शरीरम्, अस्माकं मनः, अस्माकं बुद्धिः, वस्तु, भावना, विचाराः, एतत् सर्वं यस्य जनस्य या चेतना अस्ति, यद् नाम अस्ति, यद् रूपम् अस्ति, तत् सर्वं कस्मात् समुत्पन्नं, केन समुत्पन्नं, तर्हि ब्रह्मतत्त्वेन समुत्पन्नं। तद् ब्रह्मतत्त्वं न विस्मर्तव्यम्। इदं ब्रह्मतत्त्वं व्यापकम् अस्ति, अस्माभिः तद् व्यापकं स्वरूपं न अवलोक्यते।
नावलोक्यते इति कृत्वा न स्मर्यते, न स्मर्यते इति कृत्वा न उच्चार्यते, न उच्चार्यते इति कृत्वा न अस्माकं व्यवहारे अस्ति इति कृत्वा पारमार्थिकात् ज्ञानात् वयं बहु इदानीं दूरं गताः। अन्यथा पारमार्थिकदृष्ट्या अस्माभिः तत्सर्वं वक्तव्यं भवति। तर्हि अत्रापि भगवत्पादाः तथैव वदन्ति, कथयन्ति। अग्रे च उक्तं वर्तते, केनापि मृद्भिन्नतया स्वरूपं घटस्य सन्दर्शयितुं न शक्यते, अतो घटः कल्पित एव मोहान् मृदेव सत्यं परमार्थभूतम्। एतस्मिन् श्लोके आदौ पदच्छेदः। केनापि मृद्भिन्नतया स्वरूपं घटस्य सन्दर्शयितुं न शक्यते, अतः घटः कल्पितः एव मोहात् मृत् एव सत्यं परमार्थभूतम् इति पदच्छेदः। तर्हि मृत्तिकया एव निर्मितः घटः अस्ति, कुम्भः अस्ति, किन्तु अस्माभिः प्रयोगः भिन्नः कृतः। मृत्तिकया निर्मितः घटः अस्ति। कश्चित् पृच्छति, अस्माकं गृहे यदि एकः कुम्भः अस्ति, कश्चित् पृच्छति किमिदं, तर्हि अस्माभिः पूर्णं वाक्यं वक्तव्यं भवति। यत् भवतो एवमेव दृष्ट्वापि ज्ञातुं शक्यते, किन्तु यदि व्यवहारे वाची नास्ति चेत् पुनः तद् ज्ञानं स्थिरं नास्ति। अतः अस्माभिः वक्तव्यं भवति, मृत्तिकया निर्मितः घटः अस्ति, अयं कुम्भः मृत्तिकया निर्मितः अस्ति इति अस्माभिः वक्तव्यं भवति। वयं तथा न वदामः, केवलं कुम्भस्य उल्लेखं कुर्मः। अयं कुम्भः, इयं शय्या, अयं। तर्हि एवं प्रकारेण यस्य यस्य वस्तुनः अयं ग्रन्थः, एवं प्रकारेण यस्य यस्य अस्माभिः उल्लेखः क्रियते तत्र तत्र पारमार्थिकदृष्ट्या अस्माभिः उल्लेखः न क्रियते। अतः अस्माकं भ्रमः अस्ति, अस्माकं कल्पना अस्ति, अस्माकं वाग्व्यवहारः तादृशः अस्ति इति कृत्वा वयं केवलं घटस्य, कुम्भस्य, ग्रन्थस्य, यन्त्रस्य, पात्रस्य एवं प्रकारेण केवलं नाम्ना प्रयोगं कुर्मः, पारमार्थिकदृष्ट्या तेषां प्रयोगं न कुर्मः। नान्यथा तस्मिन् घटे, तस्मिन् कुम्भे पारमार्थिकतया यदि किमपि अस्ति चेत् मृत्तिका एव अस्ति। अतः अस्माभिः मृत्तिकया सह कुम्भस्य उल्लेखः कर्तव्यः भवति, तद्वयं न कुर्मः। अस्माकं व्यवहारे तादृशं नास्ति इति कृत्वा पारमार्थिकं ज्ञानं स्थिरं नास्ति। कस्यापि जनस्य परिचयः दीयते चेत् सर्वादौ ब्रह्मरूपेण परिचयः देयः भवति। कोऽयं जनः, यदा कश्चित् पृच्छति भवान् कुत्र वसति, अस्माकं प्रश्नः अस्ति, कश्चित् मिलति व्यवहारे, संसारे, वीथ्याम्, आपणे, कुत्रचिदपि मिलति, कश्चित् पृच्छति भवान् कुत्रत्यः, कुत्र वसति, तर्हि अस्माभिः उच्यते अहं वेरावलं वसामि, अहम् अत्र वसामि, अस्माभिः सङ्केतं दीयते। किन्तु पारमार्थिकदृष्ट्या यदि कश्चित् पृच्छति भवान् कुत्र वसति चेत् अस्माभिः वक्तव्यं भवति अहं भूतले, भूलोके, पृथिव्यां वसामि। भवान् कः इति कश्चित् पृच्छति चेत् अस्माभिः स्वपरिचयं दीयते, अनेन नाम्ना एतस्य पुत्रः, इदं मम कार्यं, इदं मम कर्मक्षेत्रम्, इयं मम कर्मस्थली, अयं मम परिचयः, एतत् सर्वम् अस्माभिः उच्यते। अन्यथा कश्चित् पृच्छति भवान् कः, अहं मानवः, अहं ब्रह्मस्वरूपः, शिवोऽहम् इति अस्माभिः वक्तव्यं भवति। किन्तु तत् पारमार्थिकदृष्ट्या अस्माभिः न उच्यते इति कृत्वा भेददृष्टिः आगच्छति। भेददृष्टिः आगच्छति इति कृत्वा यत् पारमार्थिकं ज्ञानमस्ति तस्मात् ज्ञानात् अस्माकं च्युतिः भवति, तत्र स्थिरता नागच्छति। नान्यथा अत्र भगवत्पादाः कथयन्ति यत् पारमार्थिकं सत्यं किम् अस्ति, कुम्भे पारमार्थिकं सत्यं किम्, तर्हि इयं मृत्तिका अस्ति, इयं मृत्तिका अस्ति इति वक्तव्यं भवति, वा मृत्तिकया निर्मितः कुम्भः अस्ति इति वक्तव्यं। द्वाभ्यां वाक्यप्रयोगः भवति, द्विधा वाक्यप्रयोगः भवति। एकं वाक्यप्रयोगमस्ति मृत्तिका अस्ति, भवतु कुम्भः अस्ति किन्तु मृत्तिका अस्ति, तत् तत्त्वमस्ति तात्विकदृष्ट्या। अस्माभिः करपट्टिका स्वीक्रियते, शुष्कुली स्वीक्रियते, भोजनपदार्थाः, तत्रापि अस्माभिः तात्विकदृष्ट्या अत्र गोधूमचूर्णम् अस्ति,
वयं तन्न वदामः। स्थूलकर्पट्टिका अस्ति, कर्पट्टिका अस्ति, शुष्कुली अस्ति, एवं प्रकारेण गोधूमचूर्णात् ये पदार्थाः निर्मिताः सन्ति तेषां पदार्थानां भिन्न भिन्न रूपेण भिन्न भिन्न नाम्ना एव अस्माभिः व्यवहारः क्रियते, संज्ञा च तत्र दीयते। तथा नास्ति। अत्र उक्तम् अस्ति द्वाभ्यां द्विधा वाक्यप्रयोगं कर्तुं शक्यते। एकं वाक्यमस्ति अयं कुम्भः नास्ति, मृत्तिका अस्ति। द्वितीयः वाक्यप्रयोगः अस्ति मृत्तिकया निर्मितः कुम्भः अस्ति इति पूर्णं वाक्यं वक्तव्यं भवति। वयं तन्न वदामः, अस्माकं व्यवहारे तन्नास्ति। अयं मानवः अस्ति, एतस्मिन् मानवे अपि ब्रह्मतत्त्वम् अस्ति। पश्चात् परिचयः देयः भवति यत् अहम् अनेन नाम्ना अस्मि, अहम् अत्र निवसामि, एतस्य पुत्रः अस्मि, इदं मम कार्यमस्ति, मम अवटङ्कः अयमस्ति, एवं प्रकारेण वक्तुं शक्यते। किन्तु अस्माभिः भेददृष्ट्या एव वाग्व्यवहारः चालितः इति कृत्वा पारमार्थिकं सत्यं किम् इति वयं विस्मृतवन्तः। हनुमान् एतत् परिचयं कारयति। एतस्य सम्पूर्णस्य वाक्यस्य प्रयोगः तत्र भवति। देहबुद्ध्या तु दासोऽस्मि इति पुनः पद्यमहं स्मरामि। किन्तु पारमार्थिकदृष्ट्या अपि तेन परिचयः प्रदत्तः, भौतिकदृष्ट्या अपि परिचयः प्रदत्तः, सांसारिकदृष्ट्या अपि परिचयः प्रदत्तः। तद्वत् पारमार्थिकतया आध्यात्मिकतया अपि परिचयः प्रदत्तः। आत्मबुद्ध्या त्वमेवाहम्, अर्थात् यथा त्वं ब्रह्म तद्वद् अहमपि ब्रह्म, अहं ब्रह्म अस्मि इति हनुमता उक्तं। तत्र श्रीरामः शृणोति, हनुमान् वदति। तर्हि त्रिविधः परिचयः प्रदत्तः। अस्माभिरपि एवं प्रकारेण परिचयः देयः भवति। एवं प्रकारेण वस्तूनां पदार्थानाम् अवलोकनं कर्तव्यं भवति। वयं तद् नावलोकयामः, तथा न व्यवहारं कुर्मः। अतः अत्र उक्तं वर्तते यत् एतत् सर्वं भिन्नं नास्ति, एतत् सर्वमपि ब्रह्मणः कार्यमस्ति। समुद्रं पश्यामः, कश्चित् पृच्छति किमस्ति अयं, समुद्रः अस्ति? न, ब्रह्मणः कार्यमस्ति। प्रथमम् उत्तरम् अस्माकं तदस्माकं प्रथमम् उत्तरं वर्तते। पर्वतं विलोक्य यदि कश्चित् पृच्छति किमस्ति इदं, तर्हि अस्माभिः वक्तव्यं भवति ब्रह्मणः कार्यमस्ति, ब्रह्मणा निर्मितः पर्वतः अस्ति इति अस्माभिः वक्तव्यं भवति। वयं वदामः पाषाणस्य समूहः अस्ति वा पाषाणानां समूहः अस्ति, अर्थात् एकः दीर्घः पाषाणः अस्ति, पर्वतः अस्ति, एवं प्रकारेण वयं व्यवहारं कुर्मः। तन्नास्ति। ब्रह्मणः इदं कार्यमस्ति। वृक्षः अस्ति, शाखा अस्ति, लता अस्ति, पत्रमस्ति, पुष्पमस्ति, एवं प्रकारेण वयं वदामः। अत्रापि ब्रह्मतत्त्वमस्ति, एतदपि ब्रह्मणः कार्यमस्ति, एतदपि ब्रह्मणः कार्यमस्ति, इदं ब्रह्मतत्त्वमस्ति इति अस्माभिः वक्तव्यं भवति। चेत् भवति ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः, एतद् वाक्यं तदानीं सिद्धं भवति। एवमेव सिद्धं न भवति, एवमेवं तु अस्माकं वाचि भवति तद् वाक्यं। किन्तु अत्र उक्तं वर्तते यत् एतेषां सर्वेषां पदार्थानां मूलम् एकम् एव कारणमस्ति, तत् कारणमस्ति ब्रह्म। भगवत्पादाः अत्र तत् कुम्भस्य उदाहरणं दत्त्वा इदं स्पष्टं कुर्वन्ति। यदि कश्चित् आग्रहपूर्वकं कथयति ब्रह्मतत्त्वं विहाय किमस्ति, तर्हि अस्माभिः आग्रहपूर्वकं वक्तव्यं भवति यत् ब्रह्मतत्त्वं विहाय किमपि नास्ति, सर्वत्र ब्रह्मतत्त्वम् अस्ति, ब्रह्मतत्त्वं विहाय किमपि नास्ति इति अस्माभिः वक्तव्यं भवति। इदमेकं ब्रह्मतत्त्वं, सर्वत्र सर्वं ब्रह्ममयं जगत्, इदं सम्पूर्णं जगत् ब्रह्ममयम् अस्ति, सर्वं ब्रह्ममयं जगत् इति उक्तम्। अतः यः कश्चित् जनः स्वप्ने यत्किमपि पश्यति, जाग्रतावस्थायां यद् व्यवहरति, विविधान् पदार्थान्, विविधान् जीवान् यत्किमपि पश्यति स्थूललोचनाभ्यां, तत्सर्वमपि ब्रह्मणा निर्मितं वर्तते। अस्माभिः यथा स्वप्नावस्थायां यत्किमपि अवलोकितं जाग्रतावस्थायाम् आगच्छामः चेत् वयं साक्षात् स्मरामः, मया स्वप्ने यद् विलोकितं तद् मिथ्या आसीत्, वास्तविकं तु इदमस्ति। तद्वत् जाग्रतावस्थायामपि यत्किमपि अस्माभिः अवलोक्यते तत्र विविधानां पदार्थानां नामानि उच्यन्ते,
चेत् इयमपि एका स्वप्नावस्था वर्तते। अस्माभिः तत्रापि जागरणं कर्तव्यं। यद् इदं ब्रह्मतत्त्वमस्ति, इदं ब्रह्मतत्त्वमस्ति इति वक्तव्यं भवति। नान्यथा जाग्रतावस्था नास्ति, इयमपि स्वप्नावस्था वर्तते। यदा नाम्ना अस्माभिः प्रयोगः क्रियते चेत् अयं कुम्भः अस्ति, इदं पात्रमस्ति, इदं भवनम्, इदं यन्त्रम्, इदं गृहम्, इदं साधनम्, इदं यानम्, एवं प्रकारेण यदा वयं वदामः तदानीम् आध्यात्मिकदृष्ट्या भगवत्पादाः कथयन्ति सः सुप्तः अस्ति एवं च स्वप्नं पश्यति, किन्तु अत्रापि ब्रह्मतत्त्वमस्ति, अत्रापि ब्रह्मतत्त्वमस्ति। एवं प्रकारेण यदि व्यवहरति चेदेव व्यवहारः जागृतः व्यवहारः अस्ति इति भगवत्पादाः वदन्ति। अतः तथैव अस्माकं परमं सत्यम् इदमेव वर्तते। एतस्य शरीरस्य एकः अहङ्कारः अस्ति इति कृत्वा वयं पृथक् पृथक्तया वदामः, भिन्न भिन्नतया परिचयं दद्मः, परिचयं प्राप्नुमः। तत्र कारणभूतं तत्त्वमस्ति अहङ्कारः। अहङ्कारेण कोऽन्योऽस्ति सदृशो मया, एतादृशः भावः जागृतः भवति। आढ्यो विजनवानस्मि, कोऽन्योऽस्ति सदृशो मया, यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञान विमोहिताः। एतादृशः भावः तत्र भगवद्गीतायां षोडशेऽध्याये दर्शितः वर्तते। तर्हि कोऽन्योऽस्ति सदृशो मया, एतस्मिन् भूतले मादृशः अन्यः कोऽस्ति, न कोऽप्यस्ति। त्वयि ब्रह्मतत्त्वमस्ति, तद्वत् तव सन्मुखे स्थितः यः जनः अस्ति तस्मिन्नपि ब्रह्मतत्त्वमस्ति। अस्माभिः तद् न स्मर्यते, किन्तु अहङ्कारात्, अज्ञानात्, अविद्यया एतत् सर्वं भवति। अतः तावत् कालपर्यन्तं वयं निद्रायाम्, अस्माभिः विचार्यते यत् दिवसः जातः, एते सर्वेपि जनाः इदानीं जागृताः सन्ति, किन्तु वास्तविकरूपेण ते जागृताः न सन्ति, अपितु इतोपि सुप्ताः सन्ति, निद्रायां सन्ति, स्वप्नान् पश्यन्ति। कारणं तेषां वाग्व्यवहारः भिन्नः दृश्यते। कारणं सर्वेषामपि पदार्थानां पृथक् पृथक् रूपेण संज्ञा दीयते, व्यवहारः क्रियते, नामोच्चारणं क्रियते, परिचयं कार्यते, किन्तु तेन समम् एव ब्रह्मतत्त्वस्यापि यदि उल्लेखः भवति, भवतु अयं पदार्थः अनेन नाम्ना प्रसिद्धः अस्ति, किन्तु ब्रह्मणः कार्यमस्ति, ब्रह्मणा निर्मितः अयं पदार्थः अस्ति, अत्रापि ब्रह्मतत्त्वमस्ति इति वयं परिचये न वदामः। तावत् कालपर्यन्तं वयं निद्रायां, तावत् कालपर्यन्तं वयं स्वप्नावस्थायां, तावत् कालपर्यन्तम् अस्माकं जागरणं नास्ति, तावत् कालपर्यन्तं वयम् अज्ञाने, तावत् कालपर्यन्तं वयं ज्ञानरहिताः इति अत्र भगवत्पादाः वदन्ति। अतः एतत् इदम् एकमेव सत्यं वर्तते, किन्तु तत् सत्यम् इदानीम् अहङ्कारेण आच्छादितम् अस्ति। अहङ्कारः अस्ति इति कृत्वा तत् सत्यम् अस्माभिः आच्छादितम्। अतः तस्य ज्ञानं न भवति, तस्य अनुभवः न भवति इति कृत्वा अस्माभिः निर्लज्जतया, निर्दोषतया न उच्यते, निर्लज्जतया अस्माभिः एतत् सर्वम् उच्यते। वाग्व्यवहारः क्रियते निर्लज्जतया, निर्दोषतया। यः न जानाति सः न वदति चेत् चलति, किन्तु जानाति तथापि तेन प्रकारेण न वदति इति अत्र उक्तम् अस्ति। इति कृत्वा निरर्थकं जल्पनं वर्तते। निरर्थकं जल्पनं, जल्पनं नाम रटनम्। एवमेव वाग्व्यवहारः, मुखमस्ति इति कृत्वा वक्तव्यं, तथा नास्ति। यद् मुखमस्ति इति कृत्वा वक्तव्यमस्ति। परमात्मना मुखं प्रदत्तमस्ति चेत् तस्य मुखस्य मया तेन प्रकारेण उपयोगः कर्तव्यः अस्ति, येन प्रकारेण पारमार्थिकतया अयम् उपयोगः अनेन कृतः इति सः वदेत्। तेन प्रकारेण मया वक्तव्यमस्ति। न मुखमस्ति इति कृत्वा वक्तव्यं, यत् स्मरणे आगतं तदुक्तं, तथा नास्ति। यः वेत्ता अस्ति, यः ज्ञाता अस्ति, यस्मिन् पारमार्थिकी बुद्धिः अस्ति, यस्मिन् अहङ्कारः नास्ति, सः तेन प्रकारेण वाग्व्यवहारं करोति। अस्माभिः यः एव ज्ञातं, विद्या विनय सम्पन्ने ब्राह्मणे गवि हस्तिनि शुनि चैव स्वपाके च पंडितः समदर्शिनः। तर्हि सर्वत्र ब्रह्मतत्त्वमस्ति, ब्रह्मणा इदं जगत् निर्मितमस्ति। एकमपि तत्त्वं जगति तादृशं नास्ति यस्मिन् तत्त्वे तत् तत्त्वं न स्यात्। सर्वेषु तत्त्वेषु तत् तत्त्वमस्ति, किन्तु यदा उल्लेखः कर्तव्यः भवति, व्यवहारे प्रयोगः कर्तव्यः भवति, तदानीं वयं न कुर्मः। इति कृत्वा पारमार्थिकं ज्ञानं बहु पृष्ठे गच्छति। अस्माकं व्यावहारिकं जगत्
व्यावहारिकं जीवनं बहु अग्रे गच्छति, अस्माभिः विचार्यते जीवनम् अग्रे गच्छति, किन्तु वास्तविकतया अग्रे नास्ति, तत् पृष्ठे अस्ति। पारमार्थिकदृष्ट्या अस्माकं जीवनं प्रगतिमयं नास्ति, अधोगतिमयं वर्तते। यदा अस्माभिः सर्वत्र ब्रह्मतत्त्वस्य उल्लेखः क्रियते चेत् अस्माभिः विचारः कर्तव्यः, इदानीं मम जीवनं विवेकचूडामणि इति ग्रन्थाधारेण चलति, नान्यथा एवमेव अस्माभिः व्यवहारः क्रियते, जीवनं चलति, वाग्व्यवहारः भवति, नाम्ना रूपेण मनसा बुद्ध्या अहङ्कारेण एतत् सर्वम् आच्छादितमस्ति इति कृत्वा वयं तथा व्यवहारं कुर्मः। तर्हि एतत् निरर्थकं प्रलपनं रटनं प्रलापः अस्ति, प्रलापः। तर्हि अत्र सद्ब्रह्मकार्यम्, एतत् सम्पूर्णं जगत् सद्ब्रह्मकार्यं, ब्रह्मणः सत्कार्यम् अस्ति। सांख्यकारिकायाम् एकः वादः आगच्छति, सत्कार्यवादः। तर्हि अत्र उक्तं सद्ब्रह्मकार्यं सकलं सदेवं युगयुगान्तरात् वा युगयुगेभ्यः सकलमपि कार्यं ब्रह्मणः एव अस्ति। तस्मिन् समयेपि ब्रह्मणा सर्वं निर्मितमासीत्, अस्मिन् समयेपि ब्रह्मणा एव सर्वं निर्मितमस्ति इति कृत्वा तन्मात्रमेतन्न ततोऽन्यदस्ति, अस्तीति यो वक्ति न तस्य मोहो, विनिर्गतो निद्रितवत् प्रजल्पः। निरर्थकतया प्रलापः भवति, यत्र ब्रह्मणः उल्लेखः नास्ति, यत्र तत्त्वस्य उल्लेखः नास्ति, यत्र पारमार्थिकी बुद्धिः नास्ति, तत्र एवमेव सर्वं प्रलपनम् अस्ति, प्रलापः अस्ति, वितण्डावादः अस्ति, झल्पनम् अस्ति। तादृशः वाग्व्यवहारः अस्ति शास्त्रदृष्ट्या। भगवत्पादाः वदन्ति चेत् अस्माभिः वक्तुं शक्यते अयं महापुरुषः वदति। व्यवहारे ये जनाः वदन्ति ते जनाः न वदन्ति अपितु झल्पन्ति। किमर्थम् एवं च झल्पति इत्यनयोः कः भेदः? यत्र पारमार्थिकं ज्ञानमस्ति एवं च किमपि उच्यते चेत् वदति, किन्तु यत्र मिथ्या ज्ञानमस्ति, केवलं व्यावहारिकं ज्ञानमस्ति, परमार्थस्य स्पर्शः अपि नास्ति चेत् सः झल्पति। अयं भेदः द्वयोः। तर्हि एवं प्रकारेण अत्र उक्तं यत् स्वप्नावस्थायाम् अस्माभिः यथा अवलोक्यते, जागृतावस्थायां सर्वं मिथ्या प्रतीयते, तद्वत् यावत् कालपर्यन्तं जगति विद्यमानानां पदार्थानाम् अपि पारमार्थिकदृष्ट्या अस्माभिः उल्लेखः न क्रियते, तावत् कालपर्यन्तं वयं स्वप्नावस्थायामेव स्मः। एवं च तदस्माकम् अज्ञानमस्ति, सा अविद्या अस्ति, तत्र कारणभूतः अहङ्कारः अस्ति। तेन कारणेन पारमार्थिकभाषायाः अस्माभिः उल्लेखः न क्रियते। नान्यथा एकः एव कुम्भः, मृत्तिकया निर्मितः कुम्भः इति ज्ञानमस्ति, किन्तु तस्य उल्लेखः नास्ति। वयं तथा न वदामः, तथा अस्माभिः वक्तव्यं भवति, मृत्तिकया निर्मितः कुम्भः अस्ति, अथवा तथा वक्तव्यं भवति, इयं मृत्तिका अस्ति, तथा न वदामः। अतः एतत् सर्वं श्रुत्वा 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 अस्मासु पारमार्थिकी दृष्टिः आगच्छेत्, तादृशः व्यवहारः आगच्छेत्, सर्वं ब्रह्मतत्त्वं व्याप्तमस्ति, ब्रह्मणः इदं कार्यमस्ति, ब्रह्मणा इदं निर्मितमस्ति, एतादृशः भावः यदि सर्वत्र चिरं तिष्ठति चेदेव अधिगतस्य ज्ञानस्य अयं लाभः वर्तते। कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। धर्मस्य विजयो भूयात्, अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः, भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।